पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् हरि ओम् श्री गुरुभ्यो नमः। कृपया सर्वे म्यूट मध्ये गच्छन्तु। वयम् अष्टमे पाठे स्मः। अत्र पाठे यत् दत्तमस्ति तत् सर्वं वयं पठितवन्तः। अभ्यासः अवशिष्टः। इदानीं वयम् अभ्यासं कुर्मः। तत्पूर्वं किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् अभ्यासं प्रति गच्छामः। अष्टमपाठस्य अभ्यासः। अभ्यासं प्रति गच्छामः वा अथवा किमपि सन्देहः अस्ति वा? अस्तु, यदा अभ्यासं कुर्मः तदा इतोपि स्पष्टं भवति। अस्तु, अधोनिर्दिष्टानां समस्तपदानां विग्रहवाक्यं लिखत। समस्तपदं दत्तम् अस्ति, अस्माभिः विग्रहवाक्यं लेखनीयम्। कर्णार्जुनयुद्धं कोऽपि अथवा कापि प्रयत्नं करोति वा? प्रथमं किं करणीयं? वदतु भगिनि। कर्णः च अर्जुनः च कर्मधार्य पदं वदतु। द्वन्द्वसमासः। एकनिमिषं भगिनि, भवती कर्णः च अर्जुनः च उक्तवती, अनन्तरं समस्तपदमपि वक्तव्यं किल? कर्णार्जुनः न तादृशं भवति वा? एतद् इतरेतर द्वन्द्वः। द्वन्द्वमध्ये इतरेतर द्वन्द्वः किल? इतरेतर द्वन्द्वः भवति चेत् एकवचनं निश्चयेन न भवति। इतरेतर द्वन्द्वमध्ये द्विवचनं भवति अथवा बहुवचनं भवति। अत्र किम् अस्ति? द्विवचनम्। अतः किं वक्तव्यं? कर्णार्जुनौ। उत्तमम्, उत्तमं। कर्णार्जुनौ, कर्ण अर्जुनौ सन्धि भवति, अतः कर्णार्जुनौ इति भवति। अस्तु महोदय, उत्तमं। कर्णार्जुनौ इतरेतर इतरेतर द्विगुसमासः, द्वन्द्वसमासः। इतरेतर द्वन्द्वः। द्वन्द्वः द्विगुः इत्युक्ते पूर्वपदं संख्यावाचकं भवति। अत्र किमपि संख्या नास्ति इति कारणात् इतरेतर द्वन्द्वः। पुनः चा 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 इति भवति किल? कर्णश्च अर्जुनश्च, अतः निश्चयेन इतरेतर द्वन्द्वः। न अग्रे कृष्ण कर्ण अर्जुनयोः एतेषां युद्धं। किमर्थम् एतेषां? एतयोः न, अत्र कर्णार्जुनयोः, कर्णार्जुनौ इति पदं प्राप्तं किल? अतः अत्रापि षष्ठी द्विवचनरूपं स्वीकरोतु। रामस्य रामयोः तादृशं कर्णार्जुनयोः। उत्तमं। युद्धं तयोः न आवश्यकं, तेन कारणेन तयोः। ओके ओके, कर्णार्जुनयोः युद्धं फुल स्टॉप।
षष्ठी विभक्ति, षष्ठी तत्पुरुषः। षष्ठी। इदानीं किं वक्तव्यं? कर्णार्जुनयोः युद्धं कर्णार्जुनयुद्धं तावदेव। अनन्तरं षष्ठी तत्पुरुषः। अत्र न पृष्टः, विग्रहवाक्यं लिखत इत्येव अत्र दत्तमस्ति, तथापि अस्माकं ज्ञानार्थं समासस्य नाम अपि वदतु। बहु उत्तमं, भवती सम्यक् कृतवती। अनन्तरं संस्कृतसाहित्यपरिचयः, अन्य कापि प्रयत्नं करोति वा? इदानीं दोषः भवति न मास्तु, दोषः अपि एकः अभ्यासः एव। न वा? अहं वदामि। वदतु भगिनि, वदतु। संस्कृतसाहित्यपरिचयः। संस्कृतसाहित्यम् इत्युक्ते संस्कृतस्य साहित्यं, विशेषणपूर्वपद कर्मधारयः। न, संस्कृतस्य साहित्यं, संस्कृतस्य साहित्यम्। अत्र षष्ठी श्रूयते किल? कर्मधारे मध्ये षष्ठी न श्रूयते एव। इदानीं पुनः एकनिमिषम्, इदानीं पुनः दोषं विना वदतु। भवती इदानीं सम्यक् उक्तवती, वदतु। संस्कृतसाहित्यम् इत्युक्ते संस्कृतस्य साहित्यं, तद् षष्ठी तत्पुरुष समासः। उत्तमम्। अनन्तरं संस्कृतसाहित्यपरिचयः इत्युक्ते संस्कृतसाहित्यस्य परिचयः, तदपि षष्ठी एव महोदय। आम् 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 आम्, संस्कृतसाहित्यस्य परिचयः। अतः अत्र षष्ठी श्रूयते किल? अतः षष्ठी तत्पुरुषः। षष्ठी तत्पुरुषः। उत्तमम्। पवित्रतीर्थस्नानं प्रयत्नं करोति वा महोदय? पवित्रतीर्थ विशेष पवित्रतीर्थं विशेषणपूर्वपदं किञ्चित् स्पष्टम् उच्चारणम् आवश्यकं। पवित्रं तीर्थं, पवित्र न इदानीम् एकैक पदं वदामः किल? अतः पवित्रं तीर्थम् इति वदतु, नो चेत् पवित्रं च तत् तीर्थं च इति द्विविधा वयं लेखितुं शक्नुमः। अनन्तरम् एषः कर्मधारयः, विशेषणपूर्वपद कर्मधारय। पुनः वदति वा भगिनी? सम्यक्। पवित्रं तीर्थं विशेषणपूर्वपदं कर्मधारय। तद् पूर्वं पवित्रं तीर्थम् उक्तवती, अनन्तरं समस्तपदमपि वक्तव्यं। पवित्रं तीर्थं, पवित्रतीर्थं। समसनं करोतु। प्रथम स्टेप् एक समसनम्, अनन्तरं द्वितीय स्टेप् अन्य एक बृहत् समसनं भवति। अतः पवित्रं च तत् तीर्थं च पवित्रतीर्थं कर्मधारय इति वदतु, अथवा एतदपि विशेषणपूर्वपद कर्मधारय वदतु। अनन्तरम् उत्तरपदं किं? पवित्रतीर्थ लास्ट् वर्ड् अत्र स्नानम् अस्ति किल? स्नानं। पवित्रतीर्थेन स्नानं, तीर्थे स्नानं। उत्तमं। पुनः वदतु। पवित्रतीर्थे स्नानं, समस्तपदं पवित्रतीर्थस्नानं, सप्तमी तत्पुरुष। किन्तु पवित्रतीर्थे स्नानं पुनः वदति वा भगिनी? पवित्रतीर्थे स्नानं, पवित्रतीर्थस्नानं, अतः सप्तमी तत्पुरुषः। उत्तमं, सप्तमी तत्पुरुषः। देवसेवा भाग्यं,
अहं वदामि वदतु वदतु। देवेभ्यः सेवा चतुर्थी तत्पुरुषः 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 देवसेवा देवसेवा इति भाग्यं संभावना पूर्वपद कर्मधारय। अत्र वदामि, अत्र देवस्य सेवा अथवा देवानां सेवा एव देवसेवा भवति किल। यस्य कस्यापि सेवां करोति किल, अत्र षष्ठी एव उचितं भवति किल। देवस्य सेवा, देवस्य सेवा, किमपि मनुष्यस्य सेवा, गजस्य सेवा, देवर्गळुक्कु सेवे तमिळ् न आनयतु, तद् कन्फ्यूषन् भवति। देवस्य सेवा, महिलानां सेवा, शिशोः सेवा, अतः अत्र षष्ठी उचितं भवति। देवस्य सेवा षष्ठी तत्पुरुषः न देवस्य सेवा देवसेवा इति समस्तपदमपि वक्तव्यं। देवस्य सेवा देवसेवा देवसेवा षष्ठी तत्पुरुषः। अनन्तरं देवसेवा इति भाग्यं भवान् संभावना इति उक्तवान् किल। संभावना कदा भवति? संभावना पूर्वपदे। संभावना कदा भवति? नियमः कः? देवसेवा न संभावना कदा भवति? नियमः कः? संभावना कर्मधारयः न स्मरति वा? उत्तरपदम् एक जातिवाचकं भवति, पूर्वपदं व्यक्तिवाचकं तस्मिन् तस्यां जात्यां। भाग्यं जाति न, वाक्यं जातीया, जनरल जाति इस् नाट् जनरल। जाति इस् अ ग्रूप। अश्वः एक जाति, मृगाणां मध्ये अश्वः एक जाति, अनन्तरं मनुष्यः एक जाति। एक जाति इस् अ ग्रूप। तत्र एक सर्पः एक जाति, अत्र भाग्यम् एक जाति नास्ति। अतः अन्य कोऽपि ट्रै करोति वा? आं महोदय, देवसेवायाः भाग्यं वदामि। न एकैक वदतु, सर्वेषां समये। देवसेवायाः भाग्यं, देवसेवायाः भाग्यं वा? देवसेवां कर्तुं यत् मिलति तत् भाग्यम्। अस्तु अस्तु, देवसेवायाः भाग्यम् इति उक्त्वा भवान् एतत् षष्ठी तत्पुरुष इति वदति। अस्तु, अन्य एका भगिनी किमपि तद् बहु उचितं। देवसेवा एव भाग्यं, देवसेवा एव भाग्यं, देवसेवा भाग्यम्। अवधारणा पूर्वपद कर्मधारयः। महोदय, देवसेवायाः भाग्यं प्राप्नुमः किल। देवसेवा कर्तुं न देवसेवा कर्तुं न, देवसेवायाः भाग्यं। देवसेवायाः भाग्यं भवतः भाग्यं न भवति, भवतः भाग्यं न भवति, देवसेवायाः भाग्यं भवति। अस्तु अस्तु, किन्तु भवतः कृते किं भवति? देवसेवा एव भाग्यम् इति भवतः कृते आगच्छति तद्। आम् आम्। किन्तु इदानीं देवानां सेवा देवसेवा तेषां भाग्यम् इति तत्र अन्यत्र गच्छति, तद् अन्यत्र न गच्छति। तदापि तद् यत् अपेक्षित अर्थं न बोधयति किल। देवसेवा कर्तुं मम भाग्यं तद् देवसेवायाः भाग्यम् इति कथं तद् डिसाल्व् भवति? न भवति किल। अस्तु, तदा चतुर्थी भवति। तत् कर्तुम् अहम् इच्छामि, किन्तु एतत् शुद्धं भवति जि। एतत् देवसेवायै भाग्यम् इति भवान् वदति वा?
तदपि पुनः तत्रैव गच्छति सम्प्रदानं मम चिन्तने तद् अधिक उचितं नास्ति एतदेव बहु अधिक प्रसिद्धः देवसेवा एव भाग्यम् इति वदामः चेत् सम्यक् इति मम चिन्तनम् अस्तु महोदय देवसेवयाल् वन्द भाग्यं देवसेवया भाग्यं तृतीया भवितुं शक्यते वा देवसेवया भाग्यं प्राप्तवती अस्तु तृतीया वक्तुं शक्नोति देवसेवया भाग्यम् आम् आम् तृतीया भवितुमर्हति उत्तमं चतुर्थी भवितुमर्हति किन्तु कीदृश अर्थः अपेक्षितः इति एव विषयः एकैकं देवसेवायाः भाग्यं तदपि षष्ठी अनन्तरम् अस्तु अस्माकं कीदृशचिन्तनम् अस्ति तद् आधारीकृत्य अत्र सुपयोजयामः अस्तु महोदय अस्तु शुद्धमेव शुद्धमेव अर्थः भिन्नः भवति तावदेव इदानीम् अग्रे गच्छामः वा जी धनलाभमुदितः अहं वदामि धनस्य लाभः धनस्य लाभः षष्ठी तत्पुरुषसमासः समस्तपदमपि वदतु धनस्य लाभः धनलाभः उत्तमम् उत्तमम् अनन्तरं मुदितः धनलाभेन मुदितः तृतीया तत्पुरुषसमासः विग्रहवाक्यं वदतु धनलाभेन मुदितः धनलाभमुदितः महोदय तृतीया तत्पुरुषः उत्तमं वदतु भगिनि धनेन लाभं धनेन लाभः वदतु धनलाभः धनेन लाभः तृतीया तत्पुरुषः धनेन लाभः धनलाभ उदितः अर्थः कः वाक्यस्य मुदितः इत्युक्ते सन्तुष्टः मोदकं मुदितः इत्युक्ते सन्तुष्टः सन्तोषम् अनुभूतवान् इति अर्थे मुदितः तस्य अधिकधनलाभः इदानीं किमपि तस्य एक आपणः अस्ति इति चिन्तयतु अधिकलाभं प्राप्तवान् धनलाभं प्राप्तवान् तेन कारणेन सः सन्तुष्टः इति अस्ति मुदितः अस्तु अधो निर्दिष्टानां विग्रहवाक्यं लिखित्वा समासनाम अपि लिखत काव्यपठनाभ्यासः काव्यस्य पठनम् उत्तमं काव्यपठनं षष्ठी तत्पुरुष उत्तमं काव्यपठनस्य अभ्यासः काव्यपठन अभ्यासः उत्तमम् उत्तमं निद्राभावसमस्याग्रस्तः प्रयत्नं करोति वा किञ्चित् कष्टमस्ति निद्रायाः अभावः तद् आवश्यकं निद्रायाः अभावः तद् काच् भवति चेत् अनन्तरं सुलभं भवति निद्रायाः अभावः निद्राभावः षष्ठी तत्पुरुषसमासः उत्तमम् अनन्तरं निद्राभावः एव समस्या निद्राभावसमस्या उत्तमम् उत्तमं तदेव तस्य अवधारणपूर्वपदकर्मधारय अवधारणापूर्वपदकर्मधारय अनन्तरं अग्रे ग्रस्तः इति एकपदमपि अस्ति किल निद्रा ग्रस्तः इति अत्र पीडितः इति अर्थे पीडितः इति अर्थे निद्रा न आगच्छति अतः सः पीडितः निद्राभावसमस्यया उत्तमं
तत्र तृतीया तत्पुरुषसमासः तृतीय तत्पुरुषः निद्राभावसमस्यया ग्रस्तः ग्रस्तः निद्रा निद्राभावसमस्याग्रस्तः ग्रस्तः इति पूर्ण समस्तपदम् तृतीया अत्र तत्पुरुषसमासः अत्र यस्य कस्यापि किमपि सन्देहः अस्ति वा? अग्रे अग्रे सुन्दर नृत्य दर्शन भाग्यम् कोऽपि प्रयत्नं करोति वा अथवा कापि करोति वा? सुन्दरः नृत्यः कर्मधारय समासः एकनिमिषं भगिनि नपुंसकलिङ्गपदं नृत्यं पुंसकलिङ्गपदं सुन्दरं नृत्यं विशेषणपूर्वपद कर्मधारयः सुन्दर नृत्यं सुन्दर नृत्यस्य दर्शनं षष्ठी तत्पुरुषः सुन्दर नृत्य दर्शनं सुन्दर नृत्य दर्शनम् एव भाग्यम् अवधारणा कर्मधारयः सम्यक् अन्ये यस्य कस्यापि अस्मिन् विषये किमपि सन्देहः अस्ति वा? परिसरमालिन्यजातदोषः प्रयत्नं करोति वा? केवलं पदद्वयं स्वीकरोतु अनन्तरम् अन्यं योजयतु। परिसरमालिन्यं षष्ठी तत्पुरुषसमासः मालिन्यम् इत्युक्ते पोल्यूशन् उत्तमं पोल्यूशन् परिसरस्य मालिन्यं परिसरमालिन्यं षष्ठी तत्पुरुषसमासः अनन्तरं परिसरमालिन्येन जातः परिसरमालिन्यजातः तृतीया तत्पुरुषसमासः जातः बहु सुलभम् एकनिमिषं दोषः so next one comes परिसरमालिन्यजातः दोषः विशेषणपूर्वपद कर्मधारयः परिसरमालिन्यजात दोषः तस्य विग्रहवाक्यं कथं लिखति भवान्? परिसरमालिन्यजातः च दोषः च द्विविधा लेखितुं शक्नुमः कर्मधारय एव दोषस्य विशेषणं एतत् सर्वम् अतः परिसरमालिन्यजातः च असौ दोषः च इति एकरीत्या पूर्वं तादृशमेव लिखितवन्तः इदानीन्तनकाले किञ्चित् सिम्प्लिफै कृतवन्तः परिसरमालिन्यजातः दोषः स्पेस् कृत्वा लिखतु नो चेत् परिसरमालिन्यजातः च असौ दोषः च इति विग्रहवाक्यं भवति तदेव परिसरमालिन्यजातदोषः इति समस्तपदम् अस्तु असौ बदला सः ಕೂಡ போட்டுக்கலாம் இல்லையா सः दोषः सामान्यतया असौ एव लिखन्ति असौ एव अस्तु कारणम् असौ पुल्लिङ्गे अपि असौ स्त्रीलिङ्गे अपि असौ परिवर्तनं न भवति यदा नपुंसकलिङ्गे भवति तदा तत् इति लिखन्ति अथवा आम् तत् एव लिखन्ति तत्र अनन्तरं दूरवाणी शब्दश्रवण समनन्तरम् पदत्रयम् अस्ति पदत्रयम् चतुष्टयम् अन्य कोऽपि भवान् एकवारम् उक्तवान् किल अन्येषां अन्य कोऽपि अथवा कापि प्रयत्नं करोति वा? अहं वदामि वदतु भगिनि वदतु
दूरवाणी शब्द श्रवण समनन्तरम् दूरवाण्याः शब्दः दूरवाणी शब्दः षष्ठी तत्पुरुष समासः अப்புறம் दूरवाणी शब्दस्य श्रवणः दूरवाणी शब्द श्रवणः तदपि षष्ठी श्रवणं ओ श्रवणं श्रवणम् अस्तु पुनः वदतु दूरवाणी शब्दस्य श्रवणं दूरवाणी शब्द श्रवणं षष्ठी तत्पुरुष समासः இதுல கொஞ்சம் டவுட் இருக்கு குருஜி दूरवाणी शब्द श्रवणात् पंचमी षष्ठी द्वयमपि शुद्धम् पंचमी भवितुं शक्यते वा அதுக்கப்புறம்னால तदनन्तरंना पंचमी भवितुं शक्यते वा न जानामि महोदय षष्ठी दत्तमस्ति अतः तस्य अनन्तरम् अतः षष्ठी करोतु तत्र दूरवाणी शब्द समनन्तरं दूरवाणी श्रवण समनन्तरं षष्ठी तत्पुरुष समासः षष्ठी तत्पुरुष दूरवाणी शब्द श्रवणस्य समनन्तरं दूरवाणी शब्द श्रवण समनन्तरम् उत्तमम् इदानीं समाप्तः इदानीम् अग्रिम पाठं प्रति गच्छामः नवमः पाठः अत्रापि ईशमेव समस्तपदं किञ्चित् बृहत् अस्ति अनन्तरं तस्य डिसाल्व् कुर्मः विग्रहवाक्यं लिखामः अत्र पश्यामः चेत् सर्वे स्वीकृतवन्तः वा नवमः पाठः अत्र दत्तमस्ति कर्णाटक राज्य मुख्यमन्त्री बृहत् समस्तपदं कर्णाटक राज्य मुख्यमन्त्री अत्र पश्यामः चेत् कर्णाटक अस्ति राज्य अस्ति मुख्य अस्ति मन्त्री अस्ति एतद् कथं विग्रहवाक्यं लिखामः इत्युक्ते कर्णाटकम् इति राज्यं कर्णाटकराज्यं किल कर्णाटकम् इति राज्यम् अतः अत्र सम्भावना पूर्वपद कर्मधारयः कारणं किं राज्यं क्लास अत्र कर्णाटकम् एक इंडिविजुअल अतः कर्णाटकम् इति राज्यं कर्णाटक राज्यं संभावना पूर्वपद कर्मधारयः अनन्तरं मुख्यमन्त्री स्वीकुर्मः मुख्यः च असौ मन्त्री च अथवा मुख्यः मन्त्री मुख्यमन्त्री पुनः कर्मधारयः विशेषण पूर्वपद कर्मधारयः इदानीं पश्यतु कर्णाटक राज्यं वयं कृतवन्तः विग्रहवाक्यं वयं लिखितवन्तः लिखित्वा एक पदं वयं प्राप्तवन्तः कर्णाटक राज्यम् इति अनन्तरं मुख्यमन्त्री इति अपि वयं पुनः एक पदं प्राप्तवन्तः समस्तपदम् इदानीं पूर्व समस्तपदम् अनन्तरमुत्तर समस्तपदं द्वयमपि मिलित्वा पुनः एक बृहत् समस्तपदम् आनयामः तद् कथं भवति इत्युक्ते कर्णाटक राज्यस्य मुख्यमन्त्री षष्ठी तत्पुरुषः तदेव कर्णाटक राज्य मुख्यमन्त्री अतः एकैक अत्र एक भागः अस्ति किल तस्य विग्रहवाक्यं लिखित्वा एक समस्तपदम् आनेतुं शक्नुमः पुनः अन्यस्य अनन्तरम् एक बृहत् समस्तपदं वयं रचयितुं शक्नुमः अन्ये एकम् अत्र किमपि सन्देहः अस्ति वा अस्तु प्रथम कक्षा पाठ्यपुस्तकम् अत्र प्रथम अस्ति कक्षा अस्ति पाठ्य अस्ति पुस्तकम् अस्ति एवं कथं प्रथमा कक्षा कर्मधारयः प्रथमा च असौ कक्षा च इति अपि लेखितुं शक्नुमः नो चेत् प्रथमा कक्षा कारणं प्रथमा किमर्थं कक्षा स्त्रीलिङ्गपदम् इति कारणात् प्रथमा कक्षा अत्र च प्रथमा च सा कक्षा च सा अपि अत्र लिखितमस्ति
सामान्यतया असौ लिखन्ति कारणम् अत्र पुल्लिङ्गे वा स्त्रीलिङ्गे वा इति भ्रमणं कष्टं न भवति द्वयमपि असौ असौ इति भवति इति कारणात् सामान्यतया तद् अधिकप्रसिद्धः अत्र तादृशं लिखति तत्र दोषः नास्ति तद्दिश इदं शब्दस्य वा अथवा तद् शब्दस्य वा अथवा अधः शब्दस्य वा यत् यत् सुलभं भवति तद् ते स्वीकुर्वन्ति अनन्तरं पाठ्यं च तत् पुस्तकं च पाठ्यपुस्तकं पुनः कर्मधारयः एव अनन्तरं प्रथम कक्ष्या स्त्रीलिङ्गपदम् इति कक्ष्यायाः रमा रमायाः कक्ष्या कक्ष्यायाः प्रथमकक्ष्यायाः पाठ्यपुस्तकं प्रथमकक्ष्या पाठ्यपुस्तकम् अत्र षष्ठी तत्पुरुषः स्पष्टम् एकैक पार्ट् तस्य विग्रहवाक्यं लिखित्वा अत्र लघु समस्तपदं पुनः अन्य द्वयोः विग्रहवाक्यं लिखित्वा एक समस्तपदम् अनन्तरं पुनः ए सर्वं एक लेगो सेट् इव वयं कर्तुं शक्नुमः अन्येकम् अस्ति केरळराज्य मुख्यमन्त्री पुनः समानमेव मुख्यः च असौ मन्त्री च अथवा मुख्यः मन्त्री द्विविधा लेखितुं शक्नुमः मुख्यः मन्त्री अथवा मुख्यः च असौ मन्त्री मुख्यमन्त्री अनन्तरं केरळराज्यं केरळम् इति राज्यं सम्भावनापूर्वपदकर्मधारयः केरळराज्यस्य मुख्यमन्त्री षष्ठी तत्पुरुषः केरळराज्य मुख्यमन्त्री अत्र किमपि सन्देहः अस्ति वा अनन्तरं कर्णाटकराज्ये विद्यासचिवः सचिवः इत्युक्ते सेक्रेटरी कर्णाटकराज्ये विद्यासचिवः कर्णाटकम् इति राज्यं कर्णाटकराज्यं सम्भावनापूर्वपदकर्मधारयः अनन्तरं विद्यासचिवः विद्यायाः सचिवः एजुकेशन सेक्रेटरी विद्यायाः सचिवः अत्र षष्ठी तत्पुरुषः कर्णाटकराज्यस्य विद्यासचिवः पुनः षष्ठी तत्पुरुषः कर्णाटकराज्य विद्यासचिवः संस्कृतसाहित्यश्रेष्ठकृतयः संस्कृतसाहित्यश्रेष्ठकृतयः संस्कृतस्य साहित्यं साहित्यं इत्युक्ते लिटरेचर संस्कृतस्य साहित्यं संस्कृतसाहित्यं षष्ठी तत्पुरुषः अनन्तरं श्रेष्ठाः कृतयः कृतिः कृतयः बहुवचनम् इति कारणात् श्रेष्ठाः अत्र विशेषण विशेष्य भावः अस्ति इति कारणात् श्रेष्ठाः कृतयः पुनः कर्मधारयः संस्कृत साहित्यस्य श्रेष्ठकृतयः संस्कृत साहित्य श्रेष्ठकृतयः इति समस्तपदम् अत्र षष्ठी तत्पुरुषः अत्र किमपि सन्देहः अस्ति वा अस्तु अग्रे गच्छामः कालिदास बाणादि कविश्रेष्ठाः कालिदास कालेः दासः अथवा काल्याः दासः कालिदासः इति अपि वयं कर्तुं शक्नुमः किन्तु तस्य आवश्यकता नास्ति कारणम् एक नामपदं कालिदासः इति एक नामपदम् अतः कालिदासः इति वयं स्वीकुर्मः कालिदासः च बाणः च अतः द्वन्द्वसमासः भवति कालिदास बाणौ अनन्तरं कालिदास बाणौ आदिः अत्र आदिः दत्तम् अस्ति तस्य स्थाने आदौ सम्यक् इति मम चिन्तनं कालिदास बाणौ आदौ येषां ते अर्थः कः कालिदास बाण इत्यादि कविश्रेष्ठाः
सामान्य कविजनाः न, प्रसिद्ध कविजनाः कालिदास बाण अनन्तरं लिखतु मम्मटः रुद्रकः ईदृशः विश्वनाथः अतः तादृश मागः अतः कालिदास बाणौ आदौ येषां ते अत्र आरम्भे कालिदास अस्ति अनन्तरं बाणः अस्ति अनन्तरं मम्मटः अनन्तरं विश्वनाथः रुद्रकः ये सर्वे आगच्छन्ति इति अत्र तादृशं अनन्तरं कुत्र गच्छति तद् लिस्ट् मध्ये गच्छति इति कारणात् बहुव्रीहि कालिदास बाणौ आदौ येषां ते तत्र सर्वेषां कृते गच्छति अत्र कालिदास अथवा बाण अथवा आदि अत्र अर्थः न तिष्ठति अन्यत्र गच्छति इति कारणात् बहुव्रीहि कालिदास बाणौ आदौ येषां ते बहुव्रीहि अनन्तरं ते कीदृशाः कविश्रेष्ठाः अतः कविश्रेष्ठाः पुनः तत् स्वीकुर्मः चेत् कविषु श्रेष्ठाः सप्तमी तत्पुरुषः कविश्रेष्ठाः इदानीं कालिदास बाणादयः कविश्रेष्ठाः कविश्रेष्ठाः तेषां विशेषणमेव कालिदास बाणादयः अतः कर्मधारयः विशेषण पूर्वपद कर्मधारयः स्पष्टं वा अत्र किमपि संदेहः अस्ति चेत् पृच्छतु महोदय कविश्रेष्ठः इस् विशेषणम् विशेष्यं कविश्रेष्ठः विशेष्यं कालिदास बाणादयः विशेष्यम् अस्तु अस्तु किल किं विशेष्यं किं विशेषणम् अत्र भवान् उत्तमप्रश्नं पृच्छति किन्तु एतदपि भवितुं कविश्रेष्ठाः श्रेष्ठकवयः इति अर्थे भवति किल आम् कविश्रेष्ठाः अत्र विशेष्यं भवितुम् अर्हति किल आम् महोदय आम् कविश्रेष्ठाः सामान्य कविश्रेष्ठाः एते सर्वे कविश्रेष्ठाः अत्र उपविशन्ति कविश्रेष्ठाः उपविशन्ति अत्र विशेषण पूर्वपदं वा उत्तरपदं वा विशेषण कालिदास बाणादयः विशेषणम् इति स्वीकर्तुमपि शक्नुमः परन्तु कालिदास बाणादयः नामानि एव किल विशेषणं तु कविश्रेष्ठः भवति किल कविश्रेष्ठाः कालिदास बाणादयः इदानीं कालिदास बाणादयः कविश्रेष्ठः इति वक्तुम् इच्छति वा अथवा अत्र विद्यमान कविश्रेष्ठाः कालिदास बाणादयः इव कविश्रेष्ठाः इति वक्तुम् इच्छति वा कविश्रेष्ठानां विषये एते सामान्य कविश्रेष्ठाः न एतेषां क्लास् उपरि अस्ति कालिदास तुल्यः इति अर्थे भवति चेत् ओके ओके द्वयमपि शुद्धमेव आम् एक्चुअली एतद् समस्तपदविषये अत्र कीदृश अर्थं बोधयितुं वक्ता इच्छति अस्तु तदेव प्राधान्यं भवति अतः सन्दर्भम् अनुसृत्य इवरिन साधारण एषः सामान्यः कविः न कालिदासतुल्य कविः इति वदति चेत् अस्तु अत्र कालिदासः पुनः एक विशेषणमेव भवति अस्तु अस्तु महोदय एतद् केवलं संस्कृतसाहित्ये समस्तपदस्य बहु प्राधान्यम् अस्ति अन्य भाषासु तावत् नास्ति बहु लघु स्ट्रीट् डाग् आङ्ग्लभाषायां वदामः चेत् स्ट्रीट् डाग् फ्रूट् ट्री बहु बहु स्वल्प एव तस्य प्रयोगः अस्ति अत्र तु कादम्बरीं पठतु एक पुटं पूर्णतया संस्कृतपदं भवति
बृहत् समस्तपदम्। अस्तु अग्रे गच्छामः। नाकादिप सभाभवनमध्यं नाकादिप सभाभवनमध्यं नाकः नाकः इत्युक्ते स्वर्गः। नाक अधिप सभा भवन मध्यम् इति बहु प्रातिपदिकानि सन्ति। कथं वयम् एतत् कर्तुं शक्नुमः? तदर्थमस्ति नाकस्य अधिपः स्वर्गस्य अधिपः नाकाधिपः षष्ठी तत्पुरुषः। अनन्तरं सभाभवनं सभायाः भवनं सभाभवनं षष्ठी तत्पुरुषः। नागादिपस्य सभाभवनं नागादिसभाभवनं पुनः षष्ठी तत्पुरुषः। अनन्तरं नागादिप सभाभवनस्य मध्यं पुनः षष्ठी तत्पुरुषः। अतः ईदृशम् अत्र विग्रहवाक्यं लिखितम् अस्ति। द्वयं द्वयं स्वीकरोतु, अनन्तरं तस्य विषये विग्रहवाक्यं लिखतु, अनन्तरं पूर्ण समस्तपदस्य विग्रहवाक्यम् अत्र मिलति। अग्रे कृत दण्डकारण्य पुण्यवासः। एकः दण्डकारण्ये पुण्यवासं कृतवान् इत्यर्थे दण्डकारण्य पुण्यवासः। दण्डकम् इति अरण्यम् अरण्यं वनं दण्डकं नाम अत्र एक क्लास् अस्ति, अनन्तरं व्यक्ति अस्ति इति कारणात् संभावना पूर्वपद कर्मधारयः दण्डकारण्यं। पुण्यः वासः कर्मधारयः पुण्यवासः विशेषण पूर्वपद कर्मधारयः। अनन्तरं दण्डकारण्यस्य पुण्यवासः दण्डकारण्य पुण्यवासः षष्ठी तत्पुरुषः। अत्र दण्डकारण्ये पुण्यवासः अधिकरणम् आनयामः चेत् सप्तमी तत्पुरुषः। इदानीम् एकपदमस्ति कृतः, तदपि योजनीयं। कृतः दण्डकारण्यस्य वासः येन सह बहुव्रीहिः भवति। कारणं किमर्थमत्र बहुव्रीहिः? एतत् पदं कृतमध्ये न तिष्ठति अर्थबोधकं, दण्डकारण्यमध्ये न तिष्ठति, अथवा पुण्यः वासः यत्र कुत्रापि न तिष्ठति, अन्ये एकं पुरुषं प्रति गच्छति अथवा एक गुरुं प्रति गच्छति इति कारणात् बहुव्रीहिः। कृतः दण्डकारण्य पुण्यवासः एकः दण्डकारण्ये पुण्यवासं कृतवान् इत्यर्थे। कृतः दण्डकारण्य पुण्यवासः येन सह कृतदण्डकारण्य पुण्यवासः। अत्र किमपि सन्देहः अस्ति वा? अस्तु, इदानीं किमपि सन्देहः नास्ति चेत् वयम् अग्रे गच्छामः, अभ्यासं कुर्मः। महोदय அந்த கிருத்தங்கிறது வந்து டர்ம்ஸ் அண்டர் பகுவிரிஹி எப்படி வரும்? கிருத்த தண்டகாரண்ய புண்ணியவாசः சோ यत्र बहुव्रीहि एव भवति किल। कारणम् अर्थः अन्यत्र गच्छति किल। एक गुरुं प्रति गच्छति अथवा मनुष्यं प्रति गच्छति किल। अतः कृत मध्ये तिष्ठति वा, दण्डकारण्य मध्ये तिष्ठति वा, वासः मध्ये तिष्ठति वा, पुण्य मध्ये तिष्ठति वा न किल। अन्य एकं गुरुं, सामान्यतया दण्डकारण्ये कः वासं करोति? गुरुः एव करोति किल। एकं व्यक्ति एक व्यक्ति भवतु अथवा गुरुः भवतु अथवा मनुष्यः भवतु, अर्थः अन्यत्र गच्छति, एक विशेषणं भवति। कृतदण्डकारण्य पुण्यवासः श्रीनिवासः इदानीम् अत्र वसति। एतत् पूर्णतया एक विशेषणं भवति अन्य एक पदार्थस्य। सः पदार्थः पुरुषः भवितुमर्हति, गुरुः भवितुमर्हति, व्यक्तिः भवितुमर्हति, किमपि भवितुमर्हति। अस्तु,
अग्रे पश्यामः। आगच्छन्तु, स्वीकुर्वन्तु। अभ्यासः बहु सुलभ अभ्यासः पूरयामः। अधो लिखितानां समस्तपदानां विग्रहवाक्यं समासनाम च लिखत। दशमकक्ष्या त्रैमासिक परीक्षा। दशमकक्ष्या त्रैमासिक परीक्षा। अत्र करोति वा? प्रयत्नं करोति वा? केवलं त्रयः पूरयामः। दशमी कक्षाया। कक्ष्या, कक्ष्या स्त्रीलिङ्गपदं, क्लास्, कक्ष्या। दशमी स्त्रीलिङ्गपदम् इति कारणं दशमी, दशमी कक्ष्या पर्याप्तं। कर्मधारयः विशेषणपूर्वपदं, विशेषणपूर्वपद कर्मधारयः। अनन्तरम् अन्येकं स्वीकरोतु। मासिकी परीक्षा। त्रैमासिकी परीक्षा वा? शुद्धमेव, त्रैमासिकी परीक्षा कर्मधारयः। त्रैमासिकी परीक्षा कर्मधारयः। विशेषणपूर्वपद कर्मधारय। अनन्तरम् अत्र त्रैमासिकी अस्ति किल, तदपि समस्तपदं किल। तस्य विग्रहवाक्यं वदतु। त्रैमासिक परीक्षा। भगिनी, भवती त्रैमासिकी परीक्षा उक्तवती, बहु सम्यक्। कारणं परीक्षा स्त्रीलिङ्गम् इति कारणात् त्रैमासिकी परीक्षा कर्मधारयः। इदानीं त्रैमासिकी अत्र अस्ति किल, त्रैमासिक परीक्षा। वदतु, पुनः वदतु। त्रयाणां मासानां, न त्रयाणां मास किल, त्रयाणां मासानां समाहारः। दिगु समासः, दिगु समाहार, दिगु समाहार, दिगु त्रयाणां मासानां समाहारः। अनन्तरम् इदानीम् अन्ये किमपि अस्ति वा? पुनः अन्य एकः अस्ति किल। इदानीं त्रैमासिकपरीक्षापर्यन्तम् आगतं, दशमकक्ष्या कृतम्। इदानीं पुनः एकः लिङ्क् अस्ति किल, दशमकक्षायाः त्रैमासिकपरीक्षा। षष्ठी तत्पुरुष, षष्ठी तत्पुरुष। बहु सम्यक्। भवन्तः इदानीम् अवगतवन्तः इति मम विश्वासः अस्ति। मुख्यमन्त्री कार्यालयः अति सुलभः विषयः, बहुवारं पठितवन्तः। वदतु। मुख्यः मन्त्री, मन्त्रिः विशेषणपूर्वपद कर्मधारयः। मुख्यमन्त्री, मन्त्रिः विसर्गे किमपि न भवति। मन्त्री पुनः वदतु भगिनि, पुनः वदतु। मुख्यः मन्त्री, पूर्वपद विशेषणपूर्वपद कर्मधारयः। उत्तमं। मुख्य मन्त्रिणः कार्यालयः। षष्ठी तत्पुरुषः। मुख्यमन्त्री कार्यालयः। उत्तमं। कार्यालयः तस्य कार्यस्य आलयः। षष्ठी तत्पुरुषः। षष्ठी तत्पुरुषः, बहु उत्तमम्। अतः मुख्यः च असौ मन्त्री च मुख्यमन्त्री, नो चेत् मुख्यः मन्त्री मुख्यमन्त्री। एक संस्थापद विग्रहवाक्यम्। अनन्तरं मुख्यमन्त्री इति समस्तपदं भवति। अनन्तरं कार्यस्य आलयः, कार्यालयः अन्य एकः समस्तपदम्। अनन्तरं मुख्यमन्त्रिणः कार्यालयः,
मुख्यमन्त्रिकार्यालयः। इदानीम् अत्र पश्यतु, मुख्य एक प्रातिपदिकम्, अन्य प्रातिपदिकं मन्त्रिन् प्रातिपदिकं तदेव मन्त्री भवति। अत्र विग्रहवाक्ये मुख्यः मन्त्री इति लेखनीयं, दीर्घ ई भवति। अत्र प्रातिपदिकं मन्त्रिन्। यदा वयं समासनं कुर्मः तदा प्रातिपदिकानां एतद् रूपमानीय अनन्तरं वयं मेलयामः। यदा नकारान्तकः भवति चेत् नकारस्य लोपः भवति। मन्त्रिन् अत्र नकारः लोपः भवति, केवलं मन्त्री, तत्र ह्रस्व एव तिष्ठति। कारणं मन्त्रिन् ह्रस्व इकारः अनन्तरं नकारः, केवलं प्रातिपदिकस्तरे मन्त्रिन् एव। तदेव प्रथमाविभक्ति एकवचने मन्त्री दीर्घ ई भवति। अतः अत्र मन्त्रिन् मध्ये प्रातिपदिके नकारस्य लोपः भवति इति कारणात् मुख्यमन्त्रिकार्यालयः। स्पष्टं? मुख्यः च असौ मन्त्री च। मन्त्री च, मुख्यः च असौ मन्त्री च। अथवा अन्यत्र वयं दृष्टवन्तः मुख्यः च सः मन्त्री च अपि लेखितुं शक्नुमः। सामान्यतया वैयाकरणपुस्तकेषु च असौ एव अधिकं प्रयोगं कुर्वन्ति। अस्तु, विद्यालय क्रीडाङ्गणं वदतु, एका भगिनी वदतु। वदतु। विद्यालयः आलयः षष्टिचतुष्टयः क्रीडायाः अङ्गणं क्रीडाङ्गणं षष्टिचतुष्टयः विद्यालयस्य क्रीडाङ्गणं विद्यालये क्रीडाङ्गणं षष्टिचतुष्टयः। बहु उत्तमं, बहु उत्तमं। धन्यवादः महोदय। इदानीम् अन्य किमपि सन्देहः अस्ति वा अत्र? மகதையா திருப்பியும் கொஞ்சம் சொல்லுங்களேன். तस्य विषये यद् विद्यालये क्रीडाङ्गणं वा किं पदं न अवगच्छति भवती? विद्यालय क्रीडाङ्गणं विद्यालयस्य क्रीडाङ्गणं प्रथमं, तदेव विद्यालये क्रीडाङ्गणं किल? अतः विद्यालयस्य क्रीडाङ्गणं विद्यालयायाः भवती आरम्भस्तरे यद् अवगमनं न भवति इति वदति चेत् प्रथमं किं भवितव्यं? विद्यालयस्य क्रीडाङ्गणम् एव विद्यालये क्रीडाङ्गणं। पुनः अत्र पश्यामः चेत् विद्या इति एक प्रातिपदिकम्, आलय इति एक प्रातिपदिकम्, अनन्तरं क्रीडा इति एक प्रातिपदिकम्, अङ्गणम् इति एक प्रातिपदिकं, बहवः सन्ति। इदानीं कथं वयं एतत् द्वयोः मेलनं कृत्वा एकसमस्तपदम् आनयामः? विद्या अनन्तरम् आलय। आलय इत्युक्ते एक प्लेस् इति अर्थे भवति आलय। देवस्य आलय, देवालय इति वदामः, तादृशं। विद्यायाः आलयः। किमर्थं विद्यायाः? विद्या स्त्रीलिङ्गपदम् इति कारणात् षष्ठी। विद्यायाः आलयः विद्यालयः। विद्यालयः बहु परिचितपदं, किन्तु विद्यालयः एक पुल्लिङ्गपदं, विद्या एव स्त्रीलिङ्गपदं। विद्यायाः आलयः विद्यालयः। स्पष्टं वा? अनन्तरं क्रीडाङ्गणं, क्रीडायाः अङ्गणं क्रीडाङ्गणं, नो चेत् क्रीडार्थम् अङ्गणम्, अतः चतुर्थी भवति तत्र। क्रीडायै अङ्गणं, क्रीडाया, अत्र पुस्तके दत्तमस्ति इति चिन्तयामि, क्रीडायाः अङ्गणम् इति षष्ठी तत्पुरुषः। नो चेत् क्रीडार्थम् अङ्गणं, क्रीडार्थम् इति यदा भवति चेत् अर्थं भवति चेत् तत् चतुर्थी। अतः क्रीडायै अङ्गणं तदपि शुद्धं भवति, क्रीडाङ्गणम्। अनन्तरं विद्यालयस्य क्रीडाङ्गणं विद्यालयक्रीडाङ्गणम्। इदानीं स्पष्टं वा? पुनः सन्देहः अस्ति चेत् पृच्छतु। स्पष्टं महोदय, धन्यवादः। एक प्रातिपदिकम् अन्य द्वयोः मध्ये। इदानीं विद्या अस्ति, अनन्तरम् आलयः अस्ति, द्वयोः मध्ये कीदृशः सम्बन्धः अस्ति? एक विद्यायाः आलयः,
रामः पुल्लिङ्गपदम् इति कारणात् रामस्य इति भवति। पुंसलिङ्गे भवति चेदपि स्य एव श्रूयते, किन्तु स्त्रीलिङ्गे भवति चेत् तादृश सुप् षष्ठी एकवचन सुप् विद्या विद्यायाः रमा रमायाः। अस्तु, अग्रे गच्छामः। अग्रे इदानीं दशमपाठम् अन्तिमपाठः। कृपया सर्वे दशमपाठं स्वीकुर्वन्तु। समासः, पुनः समासविषये विग्रहवाक्यं लिखित्वा अनन्तरं समस्तपदं लिखामः, अथवा यदा समस्तपदं दत्तम् अस्ति तस्य विग्रहवाक्यं कथं लिखामः, ये सर्वं वयं बहु अभ्यासं कृतवन्तः। अत्र केचन अंशान् अत्र सूचयन्ति। अहं मध्ये मध्ये उक्तवान् एव, तद् अत्र अपि दत्तमस्ति। राजन् सखी, राजन्, सर्वे म्यूट् मध्ये कृपया गच्छन्तु। राजन् राजा भवति। राजन् पुल्लिङ्ग शब्दः, राजा राजानौ राजानः, राजा इति प्रथमाविभक्ति एकवचन रूपं, किन्तु समस्तपदं भवति चेत् महाराजः, महाराजः, महाराजा, तमिळ् मध्ये महाराजा इति वदतु भिन्नविषयः, किन्तु संस्कृते महाराजः, देवराजः, युवराजः इति अकारान्त पुल्लिङ्गे प्रातिपदिकं भवति। यदा राजन् शब्दः तद् प्रातिपदिकं यदा समसनं कुर्मः, अत्र महान् राजा इति स्वीकरोतु, तस्य समसनं करणीयं। किं करणीयं? महा, तस्य प्रातिपदिकं स्वीकरोतु। प्रातिपदिकं किं? महत्। अनन्तरं राजा, तस्य प्रातिपदिकं राजन्। इदानीं महत् राजन् इति अत्र प्रातिपदिकं मेलने भवति, किन्तु महत् स्थाने एक आदेशः अस्ति महा इति, अतः महत् स्थाने महा। अनन्तरं राजन् मध्ये नकारस्य लोपः करणीयः, कृत्वा राज अकारान्त भवति। महाराज इति प्रातिपदिकम्, अनन्तरं सुप् योजयित्वा महाराजः, अनन्तरं महाराजस्य इति रूपाणि भवन्ति। नकार अन्ते मध्ये पूर्वपदस्य प्रातिपदिकं नकारान्तः भवति चेत् नकारान्तः लोपः भवति, तद् वयं दृष्टवन्तः पूर्वम्। इदानीम् उत्तरपदे अन्ते नकारः भवति चेत् नकारस्य लोपः भवति, अनन्तरम् अकारान्तपुल्लिङ्गः भवति। अनन्तरम् अन्येक सखी, सखी ह्रस्व एक शब्दः अस्ति, पुल्लिङ्गशब्दः कविशब्दवत्, किन्तु तद् सखा इति भिन्नरीत्या तस्य रूपाणि भवन्ति। सखा इति भवति एकवचनरूपं सखा। अतः सखा, कृष्णस्य सखा उत्तममस्ति, कृष्णस्य सखा। अनन्तरं यदा समसनं कुर्मः चेत् कृष्णस्य कृष्ण, सखा तस्य किं भवति? सखी इति प्रातिपदिकं भवति। सखी प्रातिपदिकं पुनः इकारः लोपः भवति, अनन्तरं तदपि अकारः भवति, सकः भवति। कृष्णसखः एव समस्तपदं। यदा समसनं कुर्मः तदा कृष्णसखः, रामसखः, कुशेलः कृष्णसखः। विग्रहवाक्यं कुर्मः चेत् कुशेलः कृष्णस्य सखा, प्रातिपदिकं सखी। अतः यदा सखी भवति चेत् अथवा राजन् भवति चेत् समसनसमये समस्तपदे अकारः, अन्तिम अक्षरम् अकारः भवति। तदपि राजन् पुल्लिङ्गे प्रातिपदिकं, सखी अपि पुल्लिङ्गे प्रातिपदिकं, पुल्लिङ्गे भवति, अकारान्त पुल्लिङ्गः भवति। देवानां राजा देवराजः, कृष्णस्य सखा कृष्णसखः। किम् अवगतम्? यदा समसनं कुर्मः, उत्तरपदस्य प्रातिपदिकं नकारान्तः भवति चेत्, नकारस्य लोपः भवति, तद् समस्तपदम् अकारान्तः भवति। उदाहरणं देवराजः, महाराजः, युवराजः इत्यादि, तद् मनसि स्थापितं पर्याप्तम्। अनन्तरं
सखी प्रातिपदिकं पुल्लिंग प्रातिपदिकं मित्रम् इति नपुंसकलिंग प्रातिपदिकं मित्र अकारान्तः तद् समान अर्थे सखी इति अस्ति ह्रस्व इकारः तस्य सखी शब्दः प्रथमाविभक्ति एकवचने सखा भवति तदपि समसनं कुर्मः चेत् अत्र अकारान्तः भवति कृष्णसखः रामसखः इति भवति यद्यपि प्रातिपदिकं सखी इकारस्य लोपः भवति अकारान्तः भवति तत्र अनन्तरं शिवश्च केशवश्च शिवकेशवौ द्वन्द्वः भवति चेत् तत्र केवलं प्रातिपदिकद्वयं भवति चेत् तत्र द्विवचनं भवति बहवः भवति चेत् बहुवचनं भवति पुनः अत्र द्वन्द्वमध्ये उत्तरपदे अतः अन्तिम प्रातिपदिकं तस्य अन्तः अकारान्तः वा इकारान्तः वा उकारान्तः वा सर्वं दृष्ट्वा तद् अनुसृत्य अत्र बहुवचनरूपं भवति पुनः तद् पुल्लिङ्गे वा स्त्रीलिङ्गे वा तादृशमेव अत्र भवति तदेव उदाहरणम् अत्र दत्तमस्ति शिवस्य केशवस्य शिवकेशवौ इदानीं गुरुः भवति चेत् गुरुः भवति शिवगुरु शिवस्य गुरुश्च शिवगुरु भवति गुरुः गुरु द्विवचनं कारान्त इति कारणम् अस्तु अनन्तरं गुणिनः सेवा इदानीम् अत्र पश्यतु गुणिनः सेवा एक विग्रहवाक्यं समसनं कुर्मः चेत् गुणिन् सेवा इति भवति गुणिन् पूर्वपदस्य प्रातिपदिकं गुणिन् नकारान्तः अतः तद् नकारान्तस्य लोपः भवति गुणिसेवा इति भवति ह्रस्व इकारः गुणिसेवा गुणिन् एव गुणी भवति प्रथमाविभक्ति एकवचने गुणी शास्त्रिन् शास्त्री मन्त्रिन् मन्त्री गुणिन् गुणी रोगिन् रोगी भोगिन् भोगी इति रूपाणि भवन्ति नकारस्य लोपः भवति एव अस्तु अतः पश्यतु करीणः शुण्डा करीणः करिन् अस्ति याने एलिफेंट करिन् नकारस्य लोपः भवति करि एव भवति अनन्तरं शुण्डा करिशुण्डा शास्त्रीवर्यः शास्त्री पदं तस्य प्रातिपदिकं शास्त्रिन् शास्त्रिन् वर्य शास्त्रिन् नकारस्य लोपः भवति शास्त्री एव अवशिष्टः शास्त्रीवर्यः गणपाटिनः गणपाटिन् पाटिन् एव प्रातिपदिकं भवति अनन्तरं गणपाटि गृहम् अतः गणपाटिन् गणपाटि गृह गणपाटि गृह अनन्तरं गणपाटि गृहम् गुणानुरागी जनः पुनः अत्र पश्यतु रागिन् नकारान्त प्रातिपदिकं गुणानुरागिन् लोपः भवति नकारस्य अतः गुणानुरागी अत्र ह्रस्व भवति यद्यपि पदं गुणानुरागी तस्य प्रातिपदिकं गुणानुरागिन् नकारस्य लोपः भवति अतः ह्रस्व इकारः श्रूयते गुणानुरागी जनः स्पष्टम् अत्र किमपि सन्देहः अस्ति चेत् पृच्छतु यदा नकारान्त प्रातिपदिकं भवति चेत् नकारस्य लोपः भवति यदा नकारान्त पूर्वपदं भवति चेत् लोपः भवति अनन्तरं समसनं भवति अनन्तरं यदा नकारान्त प्रातिपदिकम् अन्ते भवति चेत् अत्र नकारस्य लोपः भवति अकारः भवति उदाहरणं केवलं द्वयं मस्तके स्थापयतु महाराजः देवराजः अनन्तरं तादृशमेव पुल्लिङ्ग इकारान्त सखी प्रातिपदिकं तद् किं भवति अकारान्तः भवति कृष्णसखः इति भवति एतत् सर्वं मस्तके स्थापयामः चेत् पर्याप्तम् अत्र सन्देहः अस्ति चेत् पृच्छतु नो चेत् एतत् पूरयामः अनन्तरं समाहारः समाहारः इस् कलेक्टिव् नौ द्वन्द्वमध्येपि समाहारः भवति द्विगुमध्येपि समाहारः भवति
द्वन्द्वसमाहारः पश्यामः पाणि च पादौ च एतेषां समाहारः पाणिपादम् तद् एकवचने भवति पुनः नपुंसकलिङ्गे भवति अतः पाणिद्वयम् अनन्तरं पादद्वयम् एतेषां समाहारः पञ्चानां गवां समाहारः पञ्चगवम् एतत् दिगुः अत्र दिगुः मध्ये कुत्रचित् अकारान्त नपुंसकलिङ्गे भवति कुत्रचित् ईकारान्त स्त्रीलिङ्गे भवति पञ्चवटी ईकारान्त स्त्रीलिङ्गे भवति अथवा पञ्चपात्रं तत्र अथवा पञ्चगवम् एतत् सर्वं नपुंसकलिङ्गे भवति स्पष्टं किन्तु एतत् नपुंसकलिङ्गे एव भवति कुत्र समाहारद्वन्द्वमध्ये नपुंसकलिङ्गे एव भवति किन्तु समाहारदिगु भवति चेत् अत्र नपुंसकलिङ्गे भवति अनन्तरम् अत्र ईकारान्त स्त्रीलिङ्गे अपि भवति अन्ये अपि भवति अस्तु अनन्तरं यदा द्वन्द्वः भवति द्वन्द्व अन्ते पूर्वमेव उक्तवान् अन्तिमपदस्य लिङ्गम् अनन्तरम् अकारान्तः वा इकारान्तः वा इति दृष्ट्वा अत्र रूपं भवति उदाहरणार्थं लता च वृक्षश्च लता वृक्षौ कारणम् अन्तिमपदम् उत्तरपदं वृक्ष अस्ति अनन्तरम् अत्र केवलं लता वृक्षद्वयम् अस्ति इति कारणात् द्विवचने भवति अनन्तरं वृक्ष पुल्लिङ्गपदम् इति कारणात् अकारान्त पुल्लिङ्गपदम् इति कारणात् रामशब्दवत् रामौ अतः वृक्षौ लता वृक्षौ इदानीं परिवर्तनं करोति चेत् वृक्षः च लता च इति भवति चेत् लता आकारान्त स्त्रीलिङ्गपदं तद् अन्ते भवति इति कारणात् अत्र लता लते भवति तादृशमेव वृक्षलते भवति यद्यपि द्वन्द्वः समान अर्थे भवति किन्तु अत्र अन्ते वृक्षः अस्ति इति कारणात् लता वृक्षौ इति समस्तपदम् अत्र अन्ते लता अस्ति इति कारणात् वृक्षलते इति समस्तपदं भवति तद् द्वन्द्वसमासमध्ये भवति तादृशम् अद्दं पिप्पल्याः अद्दपिप्पलि अद्दं पिप्पल्याः अद्दपिप्पलि स्त्रीलिङ्गपदम् अस्तु अव्ययीभाव समासः सर्वदा अव्ययं भवति पूर्वपदमपि अव्ययं भवति समस्तपदमपि अव्ययं भवति शक्तिम् अनतिक्रम्य बहुव्रीहि बहुव्रीहि मध्ये बहुव्रीहि एक विशेषणं भवति इति कारणात् विशेष्यस्य लिङ्गम् अनुसरति अनन्तरं विशेष्यस्य वचनम् अनुसरति सर्वम् अनुसरति इदानीं नष्टं पुस्तकं यस्य सः नष्टपुस्तकः छात्रः पुल्लिङ्गे इति कारणात् नष्टपुस्तकः नष्टं पुस्तकं यस्य सः नष्टपुस्तक प्रातिपदिकं द्वयं मेलयामः नष्टपुस्तकः भवति अनन्तरं एतद् पुल्लिङ्गे पदम् अपेक्षितम् इति कारणात् नष्टपुस्तकः नष्टं पुस्तकं यस्याः सा तदा किं भवति स्त्रीलिङ्गरूपम् आनयतु टाप् आ इति योजयतु नष्टपुस्तका छात्रा नष्टपुस्तकः छात्रः नष्टपुस्तकं यस्य तत् नपुंसकलिङ्गं नष्टपुस्तकं मित्रं पुस्तकं नष्टं मित्रस्य पुस्तकं नष्टं चेत् नष्टपुस्तकं मित्रम् अत्र शोकेन उपविशति नष्टपुस्तकं मित्रं नष्टपुस्तकः गोपालः रोदनं करोति नष्टपुस्तका उमा चिन्तयति इदानीं किं करोमि इति बहुव्रीहि सर्वदा विशेषणं भवति अतः विशेष्यस्य लिङ्गम् अनुसृत्य बहुव्रीहि तस्य अन्तः भवति पुल्लिङ्गरूपं स्वीकरोति अथवा स्त्रीलिङ्गरूपं स्वीकरोति अथवा नपुंसकलिङ्गरूपं स्वीकरोति केन कारणेन अत्र विशेषण विशेष्यः भावः अस्ति।
किमपि सन्देहः अस्ति वा? अभ्यासः अस्ति वा? पश्यामः वा? अधो निर्दिष्टानि विग्रहवाक्यानि अवलम्ब्य समस्तपदानि लिखित अभ्यासः अस्ति। 7,200। देवरायः इति राजा। देवराय राजा। देवराय राजा वा? राजा। अशुद्धम्। राजः। देवराय राजः। देवराय राजः। राजा समस्तपदे राजा एव न भवति, राजः एव भवति। समस्तपदे राजः एव शुद्धम्। व्यस्तपदे राजा शुद्धम्। अनन्तरं गणानां राजा गणराजः। शर्मावर्यः शर्मवर्यः। प्रातिपदिकं शर्मन्। शर्मा शर्मन्। शर्मन् नकारस्य लोपः भवति। शर्मवर्यः। शास्त्रिणः गृहं। शास्त्रीगृहं। शास्त्रिन् प्रातिपदिकं नकारस्य लोपः भवति, अतः शास्त्रीगृहम्। अयोध्यायाः राजा। अयोध्याराजः। वयं सर्व तमिळ् भाषायां राजा राजा इति अस्ति इति कारणात् स्खलनं भवति, अतः जागरूकतया राजः इति वदतु। अयोध्याराजः। गोविन्दस्य सखा। गोविन्दसखः। रामशब्दवत् रामः भवति किल। गोविन्दसखः। उत्तमः सखा। उत्तमः सखा। प्रातिपदिकम् उत्तम। सखा प्रातिपदिकं सखी, तद् अकारान्तः भवति, अतः उत्तम सख प्रातिपदिकं नूतन प्रातिपदिकम् उत्तम सखः भवति इति चिन्तयतु। उत्तम सखः एव शुद्धं। स्पष्टम्? अनन्तरं मुखं च नासिका च अनयोः समाहारः। अनयोः समाहारः। द्वन्द्वसमाहारः सर्वदा एकवचने भवति, नपुंसकलिङ्गे भवति। मुखनासिकं तन्निमित्तमेव दत्तमस्ति। एतद् समाहारः द्वन्द्वसमाहारः एकवचने भवति, नपुंसकलिङ्गे भवति। अद्य वयं पूरितवन्तः। समासः समाप्तः। उत्तमविषयः। अग्रे 11 पाठे समासः नास्ति, अनन्तरं 12 पाठे अपि समासः नास्ति। 10 पाठपर्यन्तं समासः अस्ति, अतः समासः अद्य समाप्तः। प्रथमपाठे द्वितीय अंशः कः? तद्धितान्तः। तद्धितविषये वयं पठामः। अत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु। अनन्तरं पुनः पुनः अभ्यासं कुर्वन्तु। अभ्यासेन एव स्पष्टं भवति। भवन्तः सर्वे गृहे पठन्ति वा? केवलं कार्तिकेयस्य वर्गे एव उपविशामि तद् पर्याप्तम् इति चिन्तनमस्ति वा? गृहे केवलं समासमेव पठनीयम् इति न, कथापठनम्, अनन्तरम् अत्र अन्यविषयाः सन्ति किल। परिचयः, काव्यपरिचयः, अनन्तरं साहित्यपरिचयः, सर्वं कृपया पठन्तु। इदानीमेव पठन्तु। अन्ते समयः एव न मिलति। उत्सवकालः, इदानीं समयः अस्ति, कृपया पठन्तु। अस्तु, किं कुर्मः इदानीं? किमपि सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयं शान्तिमन्त्रं वदतु। और सेंटेंस राम लक्ष्मण भरतादयः वनं गच्छन्ति। स्वीकुर्मः।
चेत् तस्य विग्रहवाक्यं किं भवति महोदय? रामलक्ष्मण शत्रुघ्नादयः शत्रुघ्नादयः वनं गच्छन्ति। विग्रहवाक्य कथं भवति? राम लक्ष्मण पूर्णतया वाक्यं वदतु। राम लक्ष्मण भरत शत्रुघ्न अनन्तरम् आदेयः वा? आदेयः वनं गच्छन्ति। एकनिमिषं। रामस्य लक्ष्मणस्य भरतस्य शत्रुघ्नश्च राम लक्ष्मण भरत शत्रुघ्नाः। राम लक्ष्मण भरत शत्रुघ्नाः आदौ येषां ते तद् बहुव्रीहि भवति। बहुव्रीहि एव भवति। न पूर्वपदं द्वन्द्व राम लक्ष्मण भरत शत्रुघ्नाः रामस्य लक्ष्मणस्य भरतस्य शत्रुघ्नश्च राम लक्ष्मण भरत शत्रुघ्नाः इति एकः द्वन्द्वसमासः। राम लक्ष्मण भरत शत्रुघ्नाः आदौ येषां ते इति बहुव्रीहि। बहुव्रीहि எத்தனை பேர் இருக்காங்களே எல்லாத்தையும் போயிருந்தது. ஆமா சோ அது வந்து பகுவிரீகியா நம்ம சொல்லணும் இல்லையா? அது ஆமா பகுவிரியா சொல்லணும். இவங்க கூட இன்னும் 100 பேர் போனாக்கா சோ ஏஷா அது பகுவிரீகி தே வனம் கச்சந்தி। ராமாதேக रामः आदौ येषां ते रामादयः इति वदतु। तत्र तद् बहुव्रीहिः भवति। अस्तु महोदय धन्यवादः। कारणम् आदेयः इति यदा भवती वदति तदा तत्र जनत्रयं वा जनसहस्रं वा जनशतं वा वयं न जानीमः किल। अतः सर्वम् अन्यत्र अर्थः गच्छति बहुव्रीहिः। अस्तु महोदय धन्यवादः। अनन्तरम् इदानीं शान्तिमन्त्रं वदामः वा? अद्य गुरुवासरे किल। अग्रिमसप्ताहे तद्धितविषये वयं पठामः। अस्तु शान्तिमन्त्रं वदतु भगिनि। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः।